नरो न लिप्यते पापैर्मुक्तिं मुक्तिं च विन्दति जगज्जयित्रेकमन्त्रेण रामनाम्ना सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ फलतूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ रक्षत्रायेतान्नो रघुत्तमौ आत्तसर्ज धनुषा विष्णुस्पृशा वक्षया शुभनिषङ्गसंविनौ रक्षणाय मम राम लक्ष्मणा भद्रतः पथि सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो भक्तश्रद्धयान्वितः तश्वमेधाधिकं पुण्यं सम्प्राप्येर्न ते संसारिणो नरः रामो लक्ष्मणपूर्वजौ रघुवरौ सीतापतिं काकुत्स्थं करुणाणौ गुणनिधिं पुत्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामौ रघुकुलतिलकं राघवौ रावणार्यं रामाय रामभद्राय रामचन्द्र श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणं मनसा स्मरामि श्रीरामचन्द्र चरणं वचसा गृह्णामि श्रीरामचन्द्र चरणं शिरसा नमामि श्रीरामचन्द्र चरणं शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामौ रणरङ्गधीरं राजीवनेत्रौ रघुवंशनाथं रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्